नारायणीयम् अद्ययः तु सृष्टिभेदवर्णनं वसन्ततिलक वैकुण्ठवर्धितबलोत भवत्प्रसादा दम्भोजयो निरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् संवत्सराय नमः। मिथ्याग्रहास्मि मतिरागविकोप भीतिरज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधान दूनस्तेने त्वदीयचरणस्मरणं विशुद्ध्यै व्यालाय नमः। तावत्ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानास्त्वत्पाद भक्तिरसिका जगृहुर्नवाणीं प्रत्यहाय नमः। तावत्प्रकोपमुदितं प्रतिरुन्दतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोध किल तेन सरुद्रनामा सर्वदर्शनाय नमः। एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम् अजाय नमः। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमाणभुवनत्रयभीतचेताः मा प्रजासृज तपश्चर मङ्गलायेत्याचष्टतं कमलभूर्भुवदीरितात्मा सर्वेश्वराय नमः। तस्याथ सर्गरसिकस्य मरीचिरत्रिस्तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः सिद्धाय नमः। धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैरुद्बोधितश्च विररामतमो विमुञ्चन् सिद्धये नमः। वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिमप्राप्नु वंस्तव पदाम्बुजमाश्रितोऽभूत् सर्वादये नमः। जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वब्दुभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुराधिपरुन्धिरोगान् अच्युताय नमः। इति 10मं समाप्तम्। नारायण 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 नारायण।